तृतीयस्कन्धः अथ दशमोऽध्यायः 10th chapter from श्लोका 21 गौरजो महिषकृष्टः सूकरो गवयोरुरुः गौरजो महिषकृष्णः सूकरो गवयोरुरुः गौरजो महिषकृष्णः सूकरो गवयोरुरुः द्विषभा पशवश्चेमे अविरुष्ट्रश्च सत्तम द्विषपा पशवश्चे मे अविरुद्रश्च सत्तम द्विषपा पशवश्चे मे अविरुद्रश्च सत्तम अविरुष्ट्रश्च सत्तम अविरुद्रश्च सत्तम अविरुष्ट्रश्च सत्तम अविरुष्ट्रश्च तत्सत्तम अविरुष्ट्रश्च तत्सत्तम गौरजो महिषकृष्णः सूकरो गवयोरुरुः द्विषपा पशवश्चे मे अविरुष्ट्रश्च सत्तम हरोश्वोष्पतरो गौरः शरभः चरमी तथा एते चैकशपाक्षत्तः शृणु पञ्चनखान् पशून् श्वासृगालो वृको व्याघ्रः मार्जारशशल्लकौ वासृकालो वृको व्याघ्रः मार्जारशशाल्लकौ वासृकालो वृको व्याघ्रः मार्जारशशाल्लकौ शशशल्लकौ सशशल्लकौ सिंहः कपिर्गजः कूर्मः गोधा च मकरादयः सिंहः कपिर्गजः कूर्मः गोधा च मकरादयः सिंहः कपिर्गजः कूर्मः गोधा च मकरादयः स्वासृगालो वृको व्याघ्रः मार्जारशशल्लकौ सिंहः कपिर्गजः कूर्मः गोधा च मकरादयः कङ्कगृध्रवडश्येन भासबल्लूकबर्हिणः हंससारसचक्राह्व काकोलूकादयः खगाः अर्वाक्स्रोतस्तु नवमः क्षत्तरेकविधो नृणाम् अर्वाक्स्रोतस्तु नवमः क्षत्तरेकविधो नृणाम् अर्वाक्स्रोतस्तु नवमः क्षत्तरेकविधो नृणाम् रजोऽधिका कर्मपरा दुःखे च सुखमानिनः रजोऽधिका कर्मपरा दुःखे च सुखमानिनः
रजोदिका कर्मपरा दुःखे च सुखमानिनः अर्वाक्स्नोतस्तु नवमः शतरेकविदो नृणां रजोदिकाः कर्मपरा दुःखे च सुखमानिनः वैकृतास्त्रय एवैते देवसर्गश्च सत्तमः वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मकः देवसर्गश्चाष्टविधः विबुधाः पितरोऽसुराः देवसर्गश्चाष्टविधः निबुधा पितरोऽसुराः देवसर्गश्चाष्टविधः विबुधा पितरोऽसुराः गन्धर्वाप्सरसः सिद्धा यक्षरक्षांसि चारणाः गन्धर्वाप्सरसः सिद्धा यक्षरक्षांसि चारणाः गन्धर्वाप्सरसः सिद्धा यक्षरक्षांसि चारणाः देवसर्गश्चाष्टविधः विबुधा पितरोऽसुराः गन्धर्वाप्सरसः सिद्धा यक्षरक्षांसि चारणाः भूतप्रेतपिशाचाश्च विद्याध्रा किन्नरादयः दशैते विदुराख्याताः सर्गास्ते विश्वसृक्कृताः अतः परं प्रवक्ष्यामि वंशान् मन्वन्तराणि च अदप्प परं प्रवक्ष्यामि वंशान् मन्वन्तराणि च अदः परं प्रवक्ष्यामि वंशान् मन्वन्तराणि च एवं रजप्लुतः सृष्टा कल्पादिष्वत्मभूर्हरिः एवं रजस्तुतः स्रष्टा एवं रजप्लुतः सृष्टा एवं रजस्नुतस्रष्टा कल्पादिष्वात्मभूर्हरिः नोर्मट् एवं रजप्लुतस्रष्टा कल्पादिष्वात्मभूर्हरिः सृजत्यमोघसङ्कल्प आत्मैव आत्मनमात्मना सृजत्यमोघसङ्कल्प आत्मैवात्मानमात्मना सृजत्यमोघसङ्कल्प आत्मैवात्मानमात्मना अदः परं प्रवक्ष्यामि
वंशान् मन्वन्तराणि च एवं व्रजप्लुतस्रष्टा कल्पादिष्वात्मभूर्हरिः सृजत्यमोघकल्प संकल्प आत्मैव आत्मानम् आत्मना। इति श्रीमद्भागवते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दशमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणौ गोविन्द गोविन्द। प्रेमिकेत सद्गुरु महाराज की जय।